ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तत्र अस्माकं क्रमे तद्धितेष्वपि प्राग्दिशीयप्रकरणस्य अन्तिमः पाठः गतपाठः प्रवृत्तः। तत्र तस्मिन् पाठे आरम्भे अस्माभिः सद्यः पर्तुपरार्यैर्षमः परेद्यव्यद्यपूर्वेद्युरन्येद्युरन्यतरेद्युरितरेद्युरपरेद्युरधरेद्युरुभयेद्युरुत्तरेद्युः इति सूत्रं तत्र पठितम्। अस्मिन् सूत्रे ये शब्दाः पठिताः तेषु शब्देषु किं किं निपात्यते इत्येतस्मिन् विषये अस्माभिः तत्र पूर्वतरयोः परादेशः उदारि च प्रत्ययौ संवत्सरे इदमः इष् समसण् परस्मादेज्यव्यहनि इदमोष्भावोद्यश्च पूर्वान्यान्यतरेतरापराधरो भयोत्तरेभ्यः इत्युश्च। अर्थात् पूर्व अन्य अन्यतर इतर अपर अधर उभय एभ्यः अपि एद्युस् निपात्यते। एभ्यः एद्युस् प्रत्ययः निपात्यते। किञ्च द्युश्चो भयात् वक्तव्यः इति एतानि वार्तिकानि अस्माभिः तत्र पठितानि। एतैः भाष्यवार्तिकैः अस्मिन् सूत्रे पठितेषु शब्देषु किं किं निपातितं वर्तते, का का प्रकृतिः वर्तते, कः कः च प्रत्ययः निपातितः वर्तते इति अयं विषयः तत्र पठितः। ततः प्रकारवचने थाल् इति सूत्रं पठितं। प्रकारवृत्तिभ्यः किमादिभ्यः थाल् स्यात् स्वार्थे इति तस्य अर्थः दृष्टः। प्रकारशब्दः अत्र सामान्यस्य भेदकः विशेषः कश्चन भवति, न तु सादृश्यवाचकः इति व्याख्यायां कश्चन विचारः पठितः। तदनन्तरम् इदमस्थमुः इति सूत्रम् अग्रे अस्माभिः पठितम्। प्रकारवचने थाल् इत्यस्य तेन प्रकारेण तथा येन प्रकारेण यथा इति एवं रीत्या रूपद्वयं पठितम्। इदमस्थमुः नाम इदम् इत्यस्मात् शब्दात् थमु इति प्रत्ययः भवति प्रकारवचनार्थे। थालः यमपवादः भवति इति पठितं। तत्र एतदो वाच्यः नाम एतद् शब्दादपि थमु प्रत्ययः भवति इत्यपि पठितम्। ततः एतेन अनेन एतेन वा प्रकारेण नाम अनेन प्रकारेण इति वक्तुं वयम् इत्थम् इत्यस्य शब्दस्य तत् प्रयोगं कर्तुं शक्नुमः। एतेन प्रकारेण इति च वक्तुमपि वयम् इत्थम् इत्यस्य शब्दस्य प्रयोगं कर्तुं शक्नुमः एव। अन्ते सूत्रं पठितं किमश्च इति। तत्र किम् इत्यस्मात् शब्दादपि थमु प्रत्ययः भवति। किम् इत्यस्य शब्दस्य स्थाने क इति आदेशः भवति कथम् इति रूपं साध्यते। सर्वाणि प्रायशः अव्ययानि एव अस्माभिः अस्मिन् प्रकरणे पठितानि। इदानीं एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं च तत्र चतुर्थः पाठः अन्तिमश्च पाठः प्राग्दिशीयप्रकरणस्य प्रवृत्तः। अधुना वयम् अग्रिमं प्रकरणम् आरभामहे। अग्रिमं च प्रकरणं यद्वर्तते तस्य नाम भवति व्याख्याता ग्रन्थकारः तत्र कथयन् अस्ति अथ तद्धितेषु प्रागिवीयप्रकरणम् इति। तद्धितेषु प्रागिवीयप्रकरणम् अधुना आरभ्यते इति।
समीचीनं। तत्र पञ्चमाध्यायस्य तृतीयपादस्य 96तमं सूत्रमेकम् अग्रे पठिष्यते अस्माभिः। इवे प्रतिकृतौ इति। तत्र तस्मात् तत्र इवार्थे प्रत्ययाः वक्ष्यन्ते तत्र। ततः पूर्वम् इतः च आरभ्य, कुतः आरभ्य? अधुना 27तमं यत् सूत्रम् अस्माभिः पठिष्यते, प्रथममेव सूत्रम्, इतः आरभ्य तावत् पर्यन्तं, नाम ततः पूर्वं, नाम इवे प्रतिकृतौ इत्यस्मात् पूर्वं यत् प्रकरणम् अस्ति तत् प्रकरणं प्रागीवीयप्रकरणम् इत्युच्यते। तस्य पृथक्तया एव विभागः ग्रन्थकारेण अत्र कृतः वर्तते। सम्यक् व्याख्याता कथयति, अथ प्रागीवीयप्रकरणमारभ्यते इति। प्रागीवीयप्रकरणस्य आरम्भः भवति। यद्यपि कुतः अस्य प्रकरणस्य प्रागीवीय इति नाम इति सद्यः नोक्तं वर्तते, तद् अनुपदमेव अग्रे स्पष्टीभविष्यति। इवे प्रतिकृतौ इत्यतः वयं तद्धितस्य अन्तिमं प्रकरणं पठिष्यामः, स्वार्थिकप्रकरणं। ततः पूर्वम् इदं प्रकरणम् अस्माकं भवति प्रागीवीयप्रकरणम्। एवञ्च प्रागीवीयप्रकरणस्यास्य प्रथमः एषः पाठः अस्माकं क्रमे तत्र अधुना भवति आरब्धः। समीचीनम्। उपान्तिमं च इदं प्रकरणं तद्धितप्रकरणस्य भवति। इतः परम् अन्तिमं प्रकरणं स्वार्थिकप्रकरणम् अस्माभिः पठिष्यते। ततः पूर्वम् उपान्तिमम् इदं प्रकरणं पठनीयम् अस्ति। प्रकरणस्यास्य प्रथमं तत्र सूत्रं भवति दिक्छब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति। इतः प्राक्तनं सूत्रं तत्र वस्तुतः किमश्च इति तु 25तमं सूत्रं भवति। अत्र च संख्या दृश्यते 27 इति। तर्हि मध्यस्थम् एकं सूत्रं किम् अस्ति, क्व च गतम् इति खलु जिज्ञासा जायते। यतः पादस्य अन्ते किमश्च इति सूत्रं पठितं, 25तमं सूत्रं वर्तते, तदैव सैव पादः अत्र प्रचलति। अग्रिमं सूत्रं 27 सूत्रं वर्तते इति चेत् अष्टाध्यायीं पश्यामश्चेत् इत्यतः पूर्वं सूत्रं भवति था हेतौ च छन्दसि। तच्च सूत्रं तत्र वैदिकप्रकरणे वैदिकप्रक्रियायामेव पठिष्यते, यतः छन्दसः विषयः सः वेदस्य विषयः इति कृत्वा। समीचीनम्। तर्हि इदानीं सूत्रस्य पदच्छेदः सर्वादौ द्रष्टव्यः। सूत्रे तत्र दिक्छब्देभ्यः इति एकं पदं भवति प्रथमं। पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। ततः सप्तमी पञ्चमी प्रथमाभ्यः इति द्वितीयं पदं भवति। इदमपि पञ्चम्यन्तमेव भवति, पञ्चमी विभक्तेः बहुवचनान्तम् इदं रूपं भवति। दिग्देशकालेषु इति अस्ति अग्रिमं पदं, तृतीयं पदम्। इदं पदं सप्तमी विभक्त्यन्तं भवति, सप्तमी विभक्तेः बहुवचनान्तं भवति। अस्तातिः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। प्रकृतसूत्रं प्रति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतस्माच्च वा इति अनुवर्तते। विग्रहः द्रष्टव्यः, विग्रहस्तु न दृष्ट एव। दिक्छब्देभ्यः दिशां शब्दाः दिक्छब्दाः तेभ्यः दिक्छब्देभ्यः तत्पुरुष षष्ठी तत्पुरुषसमासः अत्र वर्तते।
सप्तमी पञ्चमी प्रथमाभ्यः कथं विग्रहः? सप्तमी च पञ्चमी च प्रथमा च सप्तमी पञ्चमी प्रथमाः ताभ्यः सप्तमी पञ्चमी प्रथमाभ्यः इतरेतरयोगद्वन्द्वः च अत्र भवति। समीचीनं। ततः दिग्देशकालेषु कथं विग्रहः? दिक् च देशश्च कालश्च दिग्देशकालाः तेषु दिग्देशकालेषु इति सप्तम्यन्तम् अत्र भवति। अस्तातिः अस्तातिः इति प्रथमान्तं भवति विधीयमानं च भवति। समीचीनं। व्याख्याता कथयति सप्तम्याद्यन्तेभ्य इति मूले पश्यन्तु। सप्तम्याद्यन्तेभ्यः सप्तम्यादयः के सूत्रे ये पठिताः अथवा सप्तम्यादयः काः विभक्तयः वर्तन्ते, काः सूत्रे ये याः पठिताः वर्तन्ते? सप्तमी पञ्चमी प्रथमा एताः वर्तन्ते। सप्तमी पञ्चमी तर्हि आदिशब्देन एतासां नाम अवशिष्टयोः द्वयोः अपि ग्रहणं कर्तव्यं। नाम पञ्चमी इत्यस्याः अपि विभक्तेः प्रथमा इत्यस्याः अपि विभक्तेः ग्रहणम् अत्र कर्तव्यं। क्व? सूत्रार्थे क्व? सप्तम्यादि इति यदुक्तं, सप्तम्यादि अन्ते येषां ते सप्तम्याद्यन्ताः तेभ्यः सप्तम्याद्यन्तेभ्यः सप्तमी पञ्चमी प्रथमा इत्येताः विभक्तयः अन्ते वर्तन्ते येषां शब्दानां तेभ्यः शब्देभ्यः इत्यर्थः। एवं खलु। अग्रे कथयति दिशि रूढेभ्यः नाम तादृशाः शब्दाः ये दिगर्थे रूढाः भवन्ति। एवं खलु। नाम दिशि रूढेभ्यः नाम रूढेभ्यः इति अर्थः कुतः लभ्यते? तत्र व्याख्याता कथयति शब्दग्रहणलभ्यमिदं नाम तत्र कुतः दिक्शब्देभ्यः इत्युच्यते? दिग्भ्यः इत्येव उच्यतां। दिग्भ्यः सप्तमी पञ्चमी प्रथमाभ्यः। तर्हि शब्दग्रहणसामर्थ्यात् दिगर्थे एव रूढाः वर्तन्ते ये दिग्वाचिनः शब्दाः ते एव अत्र ग्राह्याः इति भावः। समीचीनं। रूढः अर्थात् तस्मिन् दिगर्थे एव ये व्यवहारप्रसिद्धाः वर्तन्ते शब्दाः ते एव अत्र ग्राह्याः इति भावः। समीचीनम्। अग्रे कथयति अस्तादिप्रत्ययकार अस्तु सूत्रार्थमादौ समग्रं पठामः। सप्तम्याद्यन्तेभ्यः दिशि रूढेभ्यः दिग्देशकालवृत्तिभ्यः स्वार्थे अस्तातिप्रत्ययः स्यात्। दिग्देशकालवृत्तिभ्यः स्वार्थे कः अस्तात् इति प्रत्ययो भवति इति भावः। तर्हि विषयः स्पष्टः अस्ति। कस्मात् अस्तातिप्रत्ययः? दिग्वाचकः शब्दः अपेक्षितः, स च सप्तम्यन्तः वा भवतु पञ्चम्यन्तः भवतु अथवा प्रथमान्तः भवतु। तस्मात् स्वार्थे नाम तस्य शब्दस्य यः स्वकीयः अर्थः वर्तते तस्मिन्नेव अर्थे अस्तातिः इति प्रत्ययो भवति। व्याख्याता कथयति अस्तातिप्रत्यये इकारः उच्चारणार्थः। अन्ते इकारः उच्चारणसौकर्याय गृहीतः वर्तते सूत्रकारेण। वस्तुतः सः इकारः तत्र प्रत्ययस्य भागः नास्ति। प्रत्ययस्तु अस्तात् एतावान् एव वर्तते। समीचीनं। तदेव कथयति तकारान्तः प्रत्ययः। अयं यः प्रत्ययः वर्तते सः प्रत्ययः तकारान्तः वर्तते। समीचीनम्। अग्रे कथयति संख्याया विधार्थेधः इति सूत्रपर्यन्तमिदं सूत्रम् अस्तातिवर्ज्यम् अनुवर्तते। वयम् अस्मिन्नेव पादे पञ्चमाध्यायस्य तृतीये पादे 24 सूत्रम् अग्रे पठिष्यामः। तच्च सूत्रं भवति संख्याया विधार्थेधः अर्थात् संख्यायाः विधार्थेधः इति भवति तत् सूत्रम्। समीचीनम्। अतः तत्र
तस्मात् पूर्वं पूर्वं कथयति इति सूत्रपर्यन्तमिदं पूर्वम् इति न पर्यन्तम् इदं सूत्रं किं दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इति यत् सूत्रं वर्तते अस्तातिवर्जम् अनुवर्तते नाम अस्तातिः इति नानुवर्तते अन्यानि सर्वाणि अपि पदानि इतः तावत् पर्यन्तम् अनुवृत्त्या लप्स्यन्ते अस्य सूत्रस्य कथयति अत्र विभक्तीनां दिगादीनां च न यथासङ्ख्यं व्याख्यानात् अर्थात् सूत्रे तिस्रः विभक्तयः पठिताः सप्तमी पञ्चमी प्रथमा तत्र त्रयः एव अर्थाः अपि पठिताः दिगर्थः वर्तते देशार्थः वर्तते कालार्थश्च वर्तते दिग्देशकालेषु इत्युक्तं खलु अतः तत्र सप्तम्यन्तात् तत्र दिग्वाचकात् अस्तातिः भवतु पञ्चम्यन्तात् देशवाचकात् अस्तातिः भवतु प्रथमान्तात् कालवाचकात् अस्तातिः भवतु इति नास्ति अर्थः यथासङ्ख्यमनुदेशः समानाम् अत्र न प्रवर्तते इति भावः प्रकृते कुतः यथासङ्ख्यनियमः न व्याख्यानात् नाम सप्तम्यन्तात् दिग्वाचकादेव अस्तातिप्रत्ययः अपेक्षितः इति नास्ति तस्मात् देशवाचकात् तस्मात् प्रत्ययः भवितुमर्हति अथवा कालवाचकात् तस्मात् च प्रत्ययः भवितुमर्हति एवमेव अन्यत्रापि अत्र अर्थसाङ्कर्यं भवितुम् अर्हति यथासङ्ख्यनियमः नास्ति समीचीनम् इति अस्तातिप्रत्ययविधायकं सूत्रम् इदं वर्तते सम्यक् तत्र वयं पुरस्तात् अधस्तात् इत्यादीनि उदाहरणानि अस्य द्रक्ष्यामः अग्रे साधयिष्यामः परन्तु ततः पूर्वं कानिचन सूत्राणि कानिचन तु नाम सूत्रद्वयम् अत्र आदौ उच्यमानं वर्तते ग्रन्थकारेण तत्सूत्रद्वयमपि अस्माभिः अत्र सुष्ठुतया पठनीयं तदनन्तरं युगपदेव उदाहरणानां विषये कथयिष्यति ग्रन्थकारः अथवा उदाहरणानि उपस्थापयिष्यति समीचीनं भवतु अग्रे वर्तते तत्र सूत्रं पूर्वाधरावराणामसि पुरधवश्चैषाम् इत्यस्ति सूत्रस्य पदच्छेदः द्रष्टव्यः पूर्वाधरावराणाम् इति प्रथमं पदं भवति षष्ठ्यन्तं पदं भवति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति असि इति प्रथमान्तं पदं भवति अत्र प्रथमायाः श्रवणं न भवति लुप्तप्रथमाकम् इदं पदं भवति समीचीनं व्याख्याता कथयन् अस्ति असि इति लुप्तप्रथमाकम् इति पूर्वधवश्चैषाम् इति नाम अग्रिमं पदं भवति असि इत्यस्मात् अग्रिमं पदं भवति पुरधवः इति प्रथमान्तमिदं पदं भवति तदनन्तरम् अग्रिमं पदं भवति च अव्ययपदं भवति तदनन्तरम् अन्तिमं पदं भवति येषाम् इति षष्ठ्यन्तं पदं भवति पूर्वाधरावराणामिति प्रथमम् असि द्वितीयं पुरधवः इति तृतीयं च इति चतुर्थं येषाम् इति पञ्चमम् अनेकपदम् इदं सूत्रं भवति पूर्वाधरावराणाम् इत्यस्य विग्रहः ज्ञेयः पूर्वश्च अधरश्च अवरश्च पूर्वाधरावराः तेषां पूर्वाधरावराणाम् इतरेतरयोगदन्तः अत्र अवगन्तव्यः पुनः पुरधवः इति अस्ति खलु तस्य विग्रहः कथं पुरच अध च अवच पुरधवः
इति पदद्वये समासः भवति, यस्य विग्रहः अस्माभिः दृष्टः। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इति सूत्रम् अस्तादिवर्जमत्र अनुवर्तते। अर्थात् अस्तात् इति एकं नानुवर्तते, अन्यत् सर्वमपि अनुवर्तते इति भावः। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येतानि अपि अधिकारसूत्राणि अत्र अनुवर्तन्ते। समर्थानां प्रथमाद्वा इति सूत्रात् वा इति अनुवर्तते। किञ्च अत्र यथासङ्ख्यनियमः उपस्थितः भविष्यति। व्याख्याता कथयति पूर्व अध् अव येषां द्वन्द्वात् प्रथमा बहुवचनं तदस्माभिः दृष्टमेव। अग्रे कथयति अस्तात्यर्थेति मूले पश्यामः। एभ्यः नाम केभ्यः? पूर्व अधर अवर। अस्तात्यर्थे असि प्रत्ययः स्यात्, एवं खलु? नाम सप्तम्यन्तं पञ्चम्यन्तं प्रथमान्तं च दिगर्थे रूढम्, एवं खलु? अथवा देशार्थे प्रयुज्यमानम् अथवा कालवृत्त्यर्थे वर्तते यः शब्दः, कः? पूर्वशब्दः अथवा अधरशब्दः अथवा अवरशब्दः, एतेभ्यः शब्देभ्यः स्वार्थे असि प्रत्ययः भवति इति ग्रन्थकारस्य अभिप्रायः। उक्तवान् खलु, एभ्यः अस्तात्यर्थे असि प्रत्ययः स्यात्, एवं खलु? अग्रे कथयति तद्योगे चैषां क्रमात् पूर्व अध अव इत्यादेशाः स्युः। तद्योगे नाम आदौ अस्तात्यर्थे इत्युक्तं, नाम अस्तातेः अर्थः कः? तत्र व्याख्याता स्पष्टीकरोति। दिग्देशकालवृत्तिभ्यः इत्यर्थः। अस्तातेः अर्थः नाम दिग्देशकाल, तत् गतसूत्रे यदुक्तं सः अर्थः अस्तातेः वर्तते। दिग्देशकालेषु अस्तातिः। मूले उक्तं तद्योगे चैषां नाम अस्तात् इति प्रत्ययस्य योगे, नैव असि इति प्रत्ययस्य योगे एतेषां नाम एते ये वर्तन्ते के पूर्व अधर अवर, एते ये त्रयः शब्दाः वर्तन्ते, एतेषां त्रयाणां स्थाने यथासङ्ख्यं क्रमशः एते आदेशाः भवन्ति। के? पूर्व अध अव, पूर्वधवः, एते आदेशाः भवन्ति। क्रमात् अयमर्थः उक्तः लभ्यते, यथासङ्ख्यमनुदेशः समानम् इत्यतः लभ्यते। क्रमात् पूर्व अध अव इत्यादेशाः स्युः इत्युच्यते। एवं खलु? ततः अस्मिन् सूत्रे तावत् एतावानेव विशेषः अत्र भवति। अस्यापि उदाहरणानि यानि वर्तन्ते तानि अग्रे द्रक्ष्यन्ते। पुरः, अधः, अवः इति उदाहरणत्रयम् अग्रिमं सूत्रम् उक्त्वा अग्रे उपस्थापयिष्यते ग्रन्थकारेण। समीचीनम्। इदानीम् अग्रिमं सूत्रमपि पश्यामः। अग्रे सूत्रं भवति अस्ताति च। अपि च अवधानं कुर्वन्तु, सप्तविंशं सूत्रमादौ पठितम् अस्माभिः। तदनन्तरं साक्षात् ग्रन्थकारः तत्र 29 सूत्रमानीय अस्माकं पुरतः उपस्थापितवान् अस्ति। दिक्शब्देभ्यः सप्तमी पञ्चमी, एतदनन्तरं तु दक्षिणोत्तराभ्यामतसूचि इति सूत्रं भवति, तदग्रे पठिष्यते। विभाषापरावराभ्याम् अञ्चेरूपपरिष्टात् पश्चात् छन्दसि उत्तराधरदक्षिणादातिः नवन्यतरस्यां दूरे पञ्चम्याः दक्षिणादाचाहि च दूरे उत्तराच्च इति इमानि सूत्राणि अग्रे पठिष्यन्ते। तत्र 29 सूत्रं यद्भवति उत्तराच्च एतदनन्तरं किं पूर्वापराधरावराणामसि पृथवश्चैषां तत् सूत्रम् अत्र प्रक्रियाक्रमानुरोधेन आदौ अपेक्षितं वर्तते। अतः आदौ एव तद् अत्र पठितम्। समीचीनम्। अस्तु, तर्हि पश्यन्तु, इदानीम् इतोपि अग्रे गतवान्।
तत्र नैव नैव पुरधः पूर्वाधरावराणामसि पुरधवश्चैषामि इति सूत्रसमनन्तरमेव अष्टाध्याय्यां यत् सूत्रं वर्तते तत् सूत्रम् इदानीं पठन् अस्ति यतः तस्यापि अपेक्षा आदौ वर्तते इति सूत्रं वर्तते अस्ताति च इति सूत्रे द्वे पदे स्तः अस्ताति इति एकं पदं च इति च पदान्तरं भवति एवं खलु तत्र कथयति अस्ताति इति लुप्तसप्तमीकम् अस्ताति इति पदं लुप्त नाम सप्तमी अत्र लुप्ता वर्तते इति भावः सप्तम्यन्तमिदं पदमिति भावः अतः तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थितिः अत्र अवगन्तव्या कथयति अस्ताति इति तकारान्तात् सप्तम्येकवचनं वा सत्यं नाम इकारानुबन्धः यः वर्तते अस्ताति इत्यस्मिन् प्रत्यये सः अनुबन्धः नास्ति परन्तु प्रकृते तत्र अस्तात् इति नाम अनुबन्धवर्जप्रत्ययः अस्तात् यः वर्तते तस्य सप्तम्यन्तम् इदं वर्तते अस्ताति इति इत्येवं रीत्या अपि समन्वयनमत्र प्रकारान्तरेण कृतं वर्तते युक्तिः काचित् प्रदर्शिता वर्तते इति भावः सम्यक् कथयति व्याख्याता पूर्वाधरावराणाम् इति पुरधवः इत्यनुवर्तते नाम पूर्वाधरावराणामसि पुरधवश्चैषाम् इत्यस्मात् सूत्रात् पुरधवः इत्यस्य अनुवृत्तिः भवति तदाह अस्ताताविति सम्यक् अन्येपि शब्दाः नाम तत्र दिक्शब्देभ्यः सप्तमे पञ्चमे प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इति सूत्रम् अस्तातिवर्जम् अत्र अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा एतस्माच्च वा इत्येतेषाम् अपि अनुवर्तनम् अत्र भवति समीचीनम् सूत्रार्थः उच्यते अस्तातौ परे नाम अस्तातिप्रत्ययः यदा परतः भवति तदा पूर्वादीनां पुरादयः स्युः इति एवं खलु तत्र पूर्वं किमुक्तं पूर्वाधरावराणामसि इत्यनेन किमुक्तम् एभ्यः अस्तात्यर्थे असि प्रत्ययः स्यात् तद्योगे नाम असि प्रत्यययोगे एतेषां पुर अध अव एते आदेशाः भवन्ति एतेन किमुच्यमानं वर्तते नाम अस्तातिप्रत्ययः यदा परतः भवति तदा अपि पूर्वादीनां पुरादयः स्युः नाम पूर्वादीनां स्थाने पुरादयः एते आदेशाः भवन्ति इति भावः पूर्व अधर अवर नाम असि प्रत्ययपरतः एव न अस्तातिप्रत्ययपरतः अपि एते आदेशाः पुरधवः एते त्रयः आदेशाः भवन्ति इति भावः समीचीनम् एतावदुक्त्वा ततः अग्रे उदाहरणानि अत्र उपस्थापयिष्यन्ते ततः पूर्वं व्याख्याता किञ्चित् कथयन्नस्ति कथयति यद्यपि सूत्रक्रमे पूर्वाधर इति अस्ताति इति च संख्याया विधार्थे इत्यतः प्राक् पठितम् एवं खलु संख्याया विधार्थेदः इति क्व पञ्चमाध्यायस्य तृतीयपादस्य 240 सूत्रं वर्तते ततः पूर्वमेव इदं सूत्रद्वयं पठ्यते किं पूर्वाधरावराणामसि पुरधवश्चैषां 29 सूत्रं वर्तते अस्ताति च इति 40 सूत्रं वर्तते कथयति यद्यपि एतत् सूत्रद्वयं संख्यायाः विधार्थेधः इत्यतः प्राक् पठितं कथयति तथापि अस्तातौ नाम अस्तातिप्रत्यये परतः पुराद्यादेशविधानाय नाम अस्तातिप्रत्यये परतः पुरादयः नाम पुरधवः
पुर अध अव एता इति एते आदेशाः ये वर्तन्ते एतेषाम् आदेशानां विधानाय अस्ताति च इति सूत्रम् उपन्यसनीयम्। अस्ताति च इति सूत्रं लेखनीयमेव, उपन्यसनीयं नाम अत्र पठनीयमेव इति भावः। अतः तत् सूत्रमपि अत्र पठितम्। अष्टाध्यायीक्रमे अपि ततः पूर्वमेव इदं सूत्रं पठितं वर्तते इति भावः। कथयति तत्र अनुवृत्तिप्रदर्शनाय पूर्वाधर इत्यपि सूत्रम् इहैव उपन्यस्तं। नाम अस्ताति च इत्यत्र पुरधवः एतेषाम् अनुवर्तनं खलु अपेक्षितम्। अतः पूर्वाधरावराणामपि पुरधवश्चैषाम् इति सूत्रमपि अत्रैव पठितम्। इदं प्रयोजनं भवति अस्यापि सूत्रस्य अत्र क्रमे पठनस्य। समीचीनं। ततः अग्रे कथयति। उदाहरति पुरः इति मूले पश्यन्ति भवन्ति चेत् पूर्वस्याः पूर्वावादिक् पश्यन्तु। पूर्वस्यां सप्तम्यन्तं वर्तते, पूर्वस्याः पञ्चम्यन्तं वर्तते, पूर्वा इति प्रथमान्तं वर्तते। या दिक् सा का, तस्याः कृते किं वक्तुं शक्यते? पुरः, पुरस्तात् इति वक्तुं शक्नुमः। व्याख्याता कथयति पुरः कथयति पूर्वाशब्दात् असि प्रत्ययः। नाम पुरः इत्यस्य विषये कथयति पुराशब्दात् असि प्रत्ययः केन सूत्रेण? पूर्वाधरावराणामसि पुरधवश्चैषाम् इत्यनेन। एवं खलु अस्तात्यर्थे असि प्रत्ययः इत्युक्तं खलु। प्रकृतेः पुर आदेशः, तेनैव सूत्रेण प्रकृतेः स्थाने पुर इति च आदेशो भवति। एवं खलु। पुरस् सुप्रत्ययः अव्ययादात्सुपः इत्यनेन तस्य लोपः पुरः इति अवशिष्यते इति रूपं सिद्धं भवति। समीचीनं। ततः पुरस्तात् इत्यस्ति कथयति पूर्वाशब्दात् अस्ताति प्रत्ययः केन सूत्रेण? दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इत्यनेन। एवं खलु। अतः अस्ताति प्रत्यये प्रकृतेः पुर आदेशः केन? अस्ताति च इत्यनेन। इदानीं भवन्तः अवगच्छन्तः स्युः किमर्थम् एतत् सूत्रत्रयम् अत्र पठितम्। अतः अस्ताति चेत् तदेव अस्तातु परे पूर्वादीनां पुरादयः आदेशाः भवन्ति। अतः पुर अस्तात् पुरस्तात् सुप्रत्ययः तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति पुरस्तात् इति रूपं सिद्धं भवति। समीचीनम्। एवमेव अधः अधस्तात् इति वर्तते अग्रे। तत्र कथयति व्याख्याता अधरशब्दात् असि प्रत्यये केन सह असि प्रत्ययः? पूर्वाधरावराणामसि पुरधवश्चैषाम्। सम्यक्। का स्थितिः जायते? पूर्व नैव अधरशब्दात् वर्तते खलु। तर्हि अधर अस् तदेव कथयति व्याख्याता अस्तातिप्रत्यये असि प्रत्यये अस्तातिप्रत्यये च युगपत् उच्यमानं वर्तते। अस्तातिप्रत्ययस्तु दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इत्यनेन। अतः युगपदपि रूपद्वयं साध्यमानं वर्तते व्याख्यात्रा। अधर असि अधर अस्तात् इत्यवस्थायां कथयति प्रकृतेः अध आदेशे नाम तत्र असि प्रत्ययपरतः पूर्वाधरावराणामसि पुरधवश्चैषाम् इत्यनेन सूत्रेण अध इति आदेशः भविष्यति अधर इत्यस्य स्थाने। तत्र च अस्तातिप्रत्ययपरतः अस्ताति च इत्यनेन अधर इत्यस्य स्थाने अध इति आदेशः भविष्यति। अतः कथयति व्याख्याता अधः आदेशे रूपम्। असि प्रत्ययपक्षे अधः इति अव्ययं सिद्धं भवति। अस्ताति प्रत्ययपक्षे अधस्तात् इति च तत्र अव्ययान्तरं सिद्धं भवति।
समीचीनम्। इदानीम् अवरशब्दविषये उच्यते। अग्रे अस्ति अवः इति प्रयोगः अस्ति। तत्र कथयति अवरशब्दात् असि प्रत्यये प्रकृतेः अव आदेशे रूपम्। एवं खलु। तत्र पूर्वाधरावराणामसि पुरधवश्चैषाम् इत्यनेन असि इति प्रत्ययः अवर इत्यस्य शब्दस्य स्थाने अव् इति आदेशः च तेनैव सूत्रेण विधीयते। अतः अव् अस् अवस् सस्य ऋत्विसर्गे सति अवः सोः तु अव्ययादाप्सुपः इत्यनेन नाम सुपः अव्ययादाप्सुपः इत्यनेन लुक् भवति। अतः अत्र अवः इति रूपं सिद्धं भवति। इदानीम् अस्तातिप्रत्यये परतः अपि रूपम् अत्र भवति, परन्तु तत्र कश्चन विकल्पः अस्ति उच्यमानः। स च विकल्पः अग्रे यः यत् सूत्रम् अस्माभिः पठनीयः तेन सूत्रेण ज्ञास्यते। अपि च अस्माभिः पुरः पुरस्तात् इति यद्रूपं साधितं खलु द्वयं, तस्य विग्रहः व्याख्यात्रा पूर्वमेव उक्तः। कः नैव मूलेव ग्रन्थकारेण कः विग्रहः उक्तः? पूर्वस्याम् इति वा पूर्वस्याः इति वा पूर्वा वा दिक्, पूर्वस्यां दिशि पूर्वस्याः दिशः पूर्वा वा दिक्, एवं रीत्या वा तत्र विग्रहः कर्तव्यः। सम्यक्। अधः अधस्तात् इत्यस्य विग्रहः कथम्? अधरस्याम् अधरस्याः अधरा वा दिक् इत्येवं रीत्या तत्र विभक्तित्रये अपि विग्रहः अस्माभिः ज्ञेयः। अवर इत्यस्मिन् पक्षे कथं विग्रहः इति चेत् अवरस्याम् अवरस्याः अवरादिक् इति एवं रीत्या विग्रहः तत्र च अस्माभिः अवगन्तव्यः। समीचीनम्। अयमर्थः भवति एतेषाम् अव्ययानाम् इति भावः। सम्यक्। आम्, तर्हि असि प्रत्ययपक्षे तु अवः इति रूपं दृष्टम्। अवर इत्यस्य स्थाने च अव् इति आदेशः दृष्टः। अव् इति आदेशपूर्वकम् अस्माभिः तत्र प्रयोगः अव आदेशपूर्वकः प्रयोगः च तत्र अस्माभिः दृष्टः। परन्तु अस्तातिप्रत्ययपक्षे यः विकल्पः उच्यमानः वर्तते सः विकल्पः तत्र अधुना अस्माभिः द्रष्टव्यः वर्तते। किं कथयति? विभाषावरस्य इत्यस्ति अग्रे सूत्रम्। तस्मिन् सूत्रे द्वे पदे स्तः विभाषा 41 सूत्रं वर्तते। वयं पश्यन्तः स्मः। साक्षात् तत्र अस्ताति च इति सूत्रसमनन्तरमेव इदं सूत्रं पठ्यते। अवरस्य अवरस्य इति तत्र षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। दिक्छब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेषु अस्तातिः इति सूत्रम् अस्तातिपदवर्जम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च तत्र च समर्थानां प्रथमात् वा एतस्मात् च वा इति वर्जम् अत्र अनुवर्तते। नाम तस्यापि सम्बन्धः वर्तते। अस्तु, तर्हि तत्र तदेव व्याख्याता कथयन्नस्ति। अस्ताति च इति पूर्वसूत्रात् अस्ताति इत्यनुवर्तते। पूर्वसूत्रादेव अस्तातिः इत्यस्य अनुवर्तनमत्र भवति। तदाह अवरस्येति अर्थात् सूत्रे मूले सूत्रार्थः तत्र अस्माभिः द्रष्टव्यः। तत्र उच्यते अवरस्य अस्तातौ परे अवरस्यास्तातौ परे तत् कथं तस्य विग्रहः कर्तव्यः? अवरस्य अस्तातु परे अव स्याद्वा। अस्तातु परे विकल्पेन अव इति आदेशः भवति इत्यर्थः। एवं खलु। इति सूत्रार्थः ज्ञातः। एवमिति कुत्र क्व उक्तं? तदग्रे अस्ति। परन्तु ततः पूर्वम् अवस्तात् अवर्स्तात् इति रूपद्वयं साधनीयं। नाम अस्तातिप्रत्यये परतः अवरस्याम् अवरस्याः अवरा वा दिक् इत्यस्मिन् अर्थे अवरशब्दस्य अव इति आदेशः विकल्पेन भवति। अतः अवस्तात् इत्यपि रूपं भवति, अवरस्याम् इत्यपि च तत्र रूपं भवति इति भावः।
अवरशब्दस्य अर्थाः तत्र भवन्ति एव, भिन्नः भिन्नः अर्थः भवितुमर्हति। दिग्वाचकत्वं तु अस्त्येव। कथयति अग्रे, एवमिति मूले पश्यन्तु, एवं देशे काले च इति। नाम एवं देशार्थे अपि, नाम देशवाचकत्वेन यदा एते शब्दाः पठ्यन्ते तदा अपि, कालार्थकाः च एते यदा शब्दाः पठ्यन्ते तदा अपि इमानि रूपाणि भवन्ति। एवमेव, नाम अर्थभेदः भवति, परन्तु एवमेव तत्र सप्तम्यन्तात् पञ्चम्यन्तात् प्रथमान्ताद् वा अस्तातिः असि च भवति। पुनः च तत्र पुरधवश्चैषाः पुरधवः इत्येते च आदेशाः तत्र प्रकृतीनां स्थाने भवन्ति। सम्यक्। अतः साक्षात् एवमेव रूपाणि देशार्थे कालार्थे चापि भविष्यन्ति। अर्थभेदः रूपभेदस्तु न इति भावः। तदेव व्याख्याता अपि कथयन् अस्ति, पूर्वपूर्वस्मात् पूर्वो वा देशः कालो वा पुरः पुरस्तादित्यादि। देशः कालः इति इत्यस्मिन् अर्थे अपि पुरः पुरस्तात्, अधः अधस्तात्, अवः अवस्तात् अवरस्तात् इत्यादीनि रूपाणि भवितुम् अर्हन्ति इति अभिप्रायः। समीचीनम्। किं कथयति अग्रे तद्द्रष्टव्यम्। पूर्वस्मिन् गुरौ इति प्रत्युदाहरणप्रसङ्गः अस्ति अग्रे। आदौ तत्र मूले प्रत्युदाहरणं यदि पश्यामः तत्र किमुक्तम्? आम्, दिशि रूढेभ्यः किम् ऐन्द्रियां वसति इत्यस्ति। एवं किल? ऐन्द्रीशब्दः यः वर्तते सः यौगिकः शब्दः वर्तते, रूढशब्दः नास्ति। इन्द्रः देवता अस्याः इत्यस्मिन् अर्थे इति विग्रहे तत्र अणि सति ऐन्द्री इति प्रयोगः साध्यते। ऐन्द्री इति शब्दः प्रसिद्धदिग्वाचकः नास्ति, यौगिकः अस्ति एषः शब्दः, रूढः नास्ति। अतः उक्तम् ऐन्द्रियां वसति। ऐन्द्रियां वसति इत्यत्र ऐन्द्री नाम तत्र ऐन्द्री इत्यस्मात् शब्दात् अत्र अस्ताति तत्र असिः वा प्रत्ययः न भवति। यतः दिशि रूढः नाम दिगर्थे रूढः अयं शब्दः नास्ति। अयं तु इन्द्रः देवता अस्य इति एवं विग्रहद्वारा प्रसङ्गानुरोधेन च तत्र यौगिकः शब्दः वर्तते, रूढः शब्दः नास्ति। समीचीनम्। अग्रे कथयति व्याख्याता, पूर्वस्मिन् गुरौ इति। अस्तु, तावत्पर्यन्तं तु आगन्तव्यमस्ति। ततः पूर्वम् अन्यदपि प्रत्युदाहरणमस्ति। कथयति, सप्तम्याद्यन्तेभ्यः किम्? नाम सप्तम्यन्तं पञ्चम्यन्तं प्रथमान्तं वा स्यात् तत्तत्पदम्। अतः तन्नास्ति यदि, तर्हि तु अयम् अस्तातिः असि वा न भवति। यथा पूर्वं ग्रामं गतः। समीचीनम्। अत्र दिग्वाचकः भवितुमर्हति, कालवाचकः वा देशवाचकः वा पूर्वशब्दः भवितुमर्हति, परन्तु तत्र अस्य नाम अत्र पूर्वशब्दः सप्तम्यन्तः नास्ति, पञ्चम्यन्तः नास्ति, प्रथमान्तोऽपि नास्ति, द्वितीयान्तः वर्तते। द्वितीयान्तस्तु नापेक्षितः खलु, विभक्तित्रयमेव तत्र अनुमतं वर्तते। अतः अत्रापि अस्तातिः वा असिः वा न भवति। अतः पूर्वं ग्रामं गतः इति वाक्यमेव वक्तव्यम् इति भावः। सम्यक्। अग्रिमं प्रत्युदाहरणम् उच्यते तत्र मूले, दिगादिवृत्तिभ्यः किम् इत्यपि खलु उच्यमानं वर्तते। कालवृत्तयः ते शब्दाः भवेयुः इति कथयति। पूर्वस्मिन् गुरौ वसति इति
कथयति पूर्वकालिकाध्यापनकर्तरि इत्यर्थः। पूर्वस्मिन् गुरौ वसति, अत्र पूर्वकालिकाध्यापनकर्त्रर्थः गम्यमानः वर्तते पूर्वशब्देन। अत्र दिगर्थः नास्ति, देशार्थः नास्ति, कालार्थोऽपि नास्ति। एवं खलु। अतः प्रकृते सप्तम्यन्तम् अस्ति चेदपि पूर्वस्मिन् इति, तथापि तस्मात् अस्तातिः असिः वा अथवा अस्य स्थाने पुर् इति आदेशो वा न भवति इति भावः। समीचीनम्। अग्रे कश्चन विचारः अस्ति, मूले उच्यमानः वर्तते। तस्य विचारस्य कृते अवतरणिकारूपेण तत्र कानिचन वचांसि कथयन् अस्ति व्याख्याता। किं कथयति? ननु दिक्शब्देभ्यः इति सामान्यविहितस्य, दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यः दिग्देशकालेष्वस्तातिः इत्यनेन कथयति सामान्यविहितस्य परादिषु सावकाशस्य अस्तातेः पूर्वाधरावरशब्देषु असिना विशेषविहितत्वेन बाधः स्यात्। एवं खलु। दिक्शब्देभ्यः सप्तमी पञ्चमी इत्यादि सूत्रं तत्र सामान्यतया विहितम्। अपि च पर इत्यादयः ये शब्दाः वर्तन्ते तत्र तस्य सावकाशत्वम् अस्ति एव खलु। पर इत्यादयः शब्दाः पूर्वाधरावराणामसि पुरधवश्चैषाम् इत्यत्र न परिगणिताः, परन्तु तेपि अस्य उदाहरणत्वेन भवितुम् अर्हन्त्येव खलु। परस्तात् इत्यादिकं वक्तुं, परस्तात् इति वक्तुम्। अतः तत्र तस्य सावकाशत्वमपि वर्तते। कस्य? दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यः दिग्देशकालेष्वस्तातिः इत्यस्य। कथयति? शब्देषु असिना नैव परादिशब्देषु सावकाशस्य अस्तातेः, नाम अस्ताति यः प्रत्ययः वर्तते तस्य पूर्वाधरावरेषु असिना, नाम पूर्व अधर अवर इत्येतेषां शब्दानां प्रसङ्गे कथयति असिना विशेषविहितेन, असिना विशेषविधानं तत्र कृतं वर्तते इति कृत्वा बाधः स्यात्। कस्य बाधः स्यात्? अस्तातेः बाधः स्यात्। एवं खलु। इत्यतः आह, अतः कथयति, किं कथयति? अस्ताति चेति इत्यादि। मूले पश्यन्तु। अस्ताति च इति ज्ञापकात् असिः अस्तातिं न बाधते। अस्ताति च इति ज्ञापकादसिरस्तातिं न बाधते इति। एवं किल। नाम कथं ज्ञापकत्वं भवति तदत्र अवगन्तव्यं। नाम अस्ताति च इति सूत्रमारब्धं खलु, तस्य अर्थः कः दृष्टः? अस्तातौ परे पूर्वादिनां पुरादयः स्युः। यदि अस्तातिं प्रबाध्य सर्वात्मना असि प्रत्ययस्य प्रवृत्तिः स्यात्, पूर्व अवर अधर एतेभ्यः अस्तातिप्रत्ययः एव न स्यात्, तर्हि अस्तातिप्रत्यये परतः पूर्वादिनां पुरादयः आदेशः अपि न स्युः खलु इति वचनं व्यर्थं स्यात्। अतः अस्ताति च इति वचनमेव तत्र ज्ञापयति यत् पूर्व अधर अवर एतत् शब्दत्रयस्य प्रसङ्गे अस्तातिं सामान्यत्वेन विहितं प्रत्ययम् असि प्रत्ययः न बाधते इति भावः। अतः अयमपि विशिष्टः सिद्धान्तः कः? कश्चन यः उक्तः, मूले एव उक्तः, अस्ताति च इति ज्ञापकात् असिरस्तातिं न बाधते, नाम असि प्रत्ययः अस्तातिप्रत्ययस्य बाधं न करोति इति भावः। समीचीनम्। आम्, अग्रे किमस्ति इति द्रष्टव्यम्।
एतावानेव विशेषः अत्र भवति। तत्र अग्रे सूत्रं वर्तते, तत् सूत्रम् अस्माभिः इदानीं पठनीयं वर्तते। सूत्रं वर्तते दक्षिणोत्तराभ्यामतसुच इति। अधुना पुनः प्राक्तनं प्रकरणम् आगतवान्, नाम नाम प्रकरणं तदेव, परन्तु सूत्रक्रमं यथावत् गृहीतवान्। नाम सप्तविंशं सूत्रं दिक्शब्देभ्यः सप्तमी पञ्चमी इत्यादि, ततः अग्रिमं सूत्रम् अधुना अत्र अस्ति पठ्यमानम्। समीचीनं। ततः दक्षिणोत्तराभ्यामतसुच इत्यस्य पदच्छेदः आदौ द्रष्टव्यः। सूत्रे दक्षिणोत्तराभ्याम् इति एकं पदं भवति, पञ्चम्यन्तम् इदं पदं भवति, पञ्चमी विभक्तेः द्विवचनान्तं च इदं पदं भवति। सम्यक्। अतसुच इति द्वितीयं पदं भवति, प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्थातिः इति सूत्रम् अस्तातिवर्जमनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा इत्यतः च वा इत्येते अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति दिग्देशकालवृत्तिभ्याम् इति शेषः, नाम कीदृशां दक्षिणोत्तराभ्यां दिग्देशकालवृत्तिभ्यां तच्च अनुवृत्त्या लभ्यते। गतसूत्रादेव अनुवर्तते। गतसूत्रात् अर्थात् दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्थातिः इत्यस्मादेव लभ्यते। मूले तत्र कथयति अस्तातेरपवादः, अस्तातिप्रत्ययं प्रबाध्य अयं प्रत्ययः प्रवर्तते इति भावः। समीचीनम्। ततः सूत्रार्थः स्पष्टः अस्ति। दक्षिणशब्दात् उत्तरशब्दाच्च उक्ते अर्थे दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यः दिग्देशकालेषु अतसुच भवति, परन्तु काभ्यां शब्दाभ्यां दक्षिणोत्तराभ्याम् इति भावः। अत एव अयम् अतसुच अस्तातिप्रत्ययस्य अपवादः वर्तते। अन्ये सर्वेपि अर्थः यः अस्ति सः प्राक्तनसूत्रे यः वर्तते स एव अत्र ग्राह्यः। केवलः प्रत्ययः याभ्यां च शब्दाभ्यां प्रत्ययः भविष्यति, तयोः शब्दयोः विशेषेण च परिगणनमत्र कृतं वर्तते। एतावानेव विशेषः। समीचीनम्। अग्रे उदाह्रियते दक्षिणतः उत्तरतः इति। एवं खलु? तर्हि दक्षिणतः अथवा उत्तरतः कथं विग्रहः कर्तव्यः? दक्षिणस्यां दिशि दक्षिणस्याः दिशि दक्षिणादिक्। एवम् उत्तरतः इत्यत्रापि उत्तरस्यां दिशि उत्तरस्याः दिशः उत्तरादिक्। एवमेव देशार्थे कालार्थे अपि इमानि एव उदाहरणानि अवगन्तव्यानि। अतः तत्र दक्षिणा इति शब्दः भवति। तस्मात् अतसुचः अतस् इति अवशिष्यते। दक्षिणा अतस् एवं किल? तदनन्तरं दक्षिणा इत्यत्र यः आकारः वर्तते तस्य यस्येति चैतन्येन लोपः भवति। दक्षिण अतस् दक्षिणतः दक्षिणतस् सस्य ऋत्विसर्गः सन्ति। दक्षिणतः सुप्तु यः आगच्छति तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति। समीचीनम्।
एवम् उत्तरतः, उत्तरा इत्यस्मात् अतसुचि सति उत्तरतः कोऽर्थः उत्तरस्यां दिशि उत्तरस्याः दिशि उत्तरादिक् इत्येवं रीत्या तत्र तस्य अर्थः भवति। समीचीनम्। अग्रे कांश्चन विषयान् कथयन् अस्ति ग्रन्थकारः। कथयति न च तसुजेव प्रत्ययोस्तु अतसुच् इति उक्तं खलु, तसुच् इत्येव प्रत्ययः उच्यताम्। तर्हि जिज्ञासा जायते दक्षिणा उत्तरा इत्यत्र विद्यमानयोः अथवा उभयत्र विद्यमानस्य आकारस्य का गतिः, यः तत्र यस्यैच्छा इत्यनेन लोपं प्रति नीतः अस्माभिः, तस्य पूर्वपक्षिसमाधानं कथयति। पूर्वपक्षिणा एव इदम् उच्यमानं वर्तते, परन्तु तस्य उच्यमानं वर्तते तथा न वक्तव्यं। न च तसुजेव प्रत्ययोस्तु कथयति। दिग्वर्तित्वे तु सर्वनाम्नः वृत्तिमात्रे इति पुंवत्वेन एव दक्षिणतः इत्यादि सिद्धमिति वाच्यम् इति न वक्तव्यम्। स्पष्टार्थत्वात् नाम दिग्वर्तित्वे नाम दिग्वर्ति यदा अयं शब्दः वर्तते दक्षिणा अथवा उत्तरा, तदा सर्वनाम्नः वृत्तिमात्रे का वृत्तिः वर्तते, तद्धितवृत्तिः वर्तते। अतः वृत्तिमात्रे सति पुंवद्भावः भविष्यति। दक्षिणा इति स्त्रीलिङ्गे विद्यमानः शब्दः दक्षिणा इत्येवं रीत्या परिवर्तितः भविष्यति। उत्तरा इति उत्तरा नाम स्त्रीप्रत्ययस्य निवृत्तिः भविष्यति इति, पापः निवृत्तिः भविष्यति इति भावः। एवं खलु। सर्वनाम्नः वृत्तिमात्रे इति पुंवत्वेन एव दक्षिणतः इत्यादि सिद्धमिति वाच्यम्। स्पष्टार्थत्वात् इति। नाम स्पष्टार्थत्वात् तत्र अतसुच् इति उक्तः इति भाति। अस्तु, अग्रे पश्यामः। अत एव भाष्ये अकारः प्रत्याख्यातः। ओह, सत्यं सत्यं। नाम इति न वक्तव्यम् इति उच्यते आदौ। किं नाम तुसच् एव प्रत्ययः भवतु, अतसुच् इति मास्तु, तुसच् इत्येव भवतु इति न वक्तव्यं। कुतः न वक्तव्यं? कुतः? यतोहि अकारपाठः अत्र स्पष्टतार्थं कृतः वर्तते। स्पष्टतार्थत्वात् अकारपाठः सूत्रे कृतः वर्तते। परन्तु भाष्यकारः तु अत्र अकारग्रहणस्य प्रत्याख्यानमेव करोति। अर्थात् भाष्यकारेण तु तुसच् इत्येव भवतु, तदग्रे कथयन् अस्ति। अतएव भाष्ये अकारः प्रत्याख्यातः, नाम अकारप्रत्ययः यः वर्तते तस्य प्रत्याख्यानं कृतं। तुसचि सति अपि सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इत्यनेन पुंवद्भावः भविष्यति। यतः उत्तरशब्दः दक्षिणशब्दः उत्तरशब्दः अनयोः सर्वनामत्वं वर्तते इति कृत्वा पूर्वपरावरदक्षिणोत्तरापराधराणाम् एवं खलु। नाम तेषां सर्वनामशब्देषु अस्माभिः एतत् शब्दद्वयमपि पठितमेव खलु। कथयति अत एव भाष्ये अकारः प्रत्याख्यातः। अग्रे कथयति केचित्तु अकारोच्चारणम् अन्यतः विधानार्थं अन्यत् तस्य प्रयोजनं पश्यन्ति। नाम अन्येपि प्रयोगाः अत्र सिद्ध्यन्ति। के प्रयोगाः कथयन्ति? तेन पुरतः इति सिद्धम् इत्याहुः। नाम पुरतः, पूर्वशब्दस्य पुर आदेशः अतसुच् प्रत्ययः। पुर् अतस् पुरतस् सस्य ऋत्विसर्गे सति पुरतः इति रूपं सिद्धं भवति। अग्रे कथयन्ति समानकालीनम् इत्यादिवत् पुरतः इति प्रामादिकमेव इति बहवः। नाम समानकालीनम् इत्यादि प्रयोगाः यथा न भवितुम् अर्हन्ति, तत्र खप् प्रत्ययः यथा न भवितुम् अर्हति, तद्वत् प्रकृते अपि पूर्वशब्दस्य अतसुचि परतः, पूर्वशब्दस्य अतसुचि परतः पुर् इति आदेशः अपि न भवितुम् अर्हति, न विहितः वर्तते सः आदेशः।
पुरः पुरस्तात् अङ्गीकुर्मः, परन्तु पुरतः अतसुचि परतः पूर्वशब्दस्य पुर् इति आदेशः न सम्भवति। अतः सः प्रयोगः तु प्रामादिकः एव वर्तते। अतः अतसुचि अकारग्रहणं यद् वर्तते तस्य प्रत्याख्यानमेव भाष्ये उक्तं मन्तव्यम् इति भाति। अत्रत्यं प्रकरणं दृष्ट्वा प्रकारान्तरेण पुरतः इति रूपं सिद्ध्यति वा इति द्रष्टव्यं। सम्यक्। अद्यतनपाठे तावत् एतावान् विचारः भवतु। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थितः भवामः। सद्यः अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागिरीयप्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।